श्रीरुद्रम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहोभ्यामुत ते नमः। यात इषुः शिवतमा शिवं बभोवते धनुः। शिवा शरव्या तव तया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशं तमया गिरिशं ताभिचाकशीः। यामिषुं गिरिशं तहस्ते बिभर्ष्यस्तवे। शिवान् गिरित्रतान् कुरु माहि गुंसीः पुरुषं जगत्। शिवेन वचसात्मा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मगं सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अहिगश्च सर्वा आजम्भयन् सर्वा आश्च यातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रः सुमङ्गलः। ये चेमागं रुद्रा अभितो दिक्षु श्रिता। सहस्रशो वैशागं हेड ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनौ विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्यां। याश्च ते हस्त इषवः पराता भगवो वप। अवतत्त्वधनुस्त्वगुं सहस्राक्षशते शुधे। निशीर्य शल्यानां मुखा शिवो नः सुमना भव। विज्यं धनुः कपर्दिनो विशल्यो बाणवागम् उत। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभोवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मयं परिभुज। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुत ते नमो बाहोभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुधिस्तवारे अस्मन्निदेहितं। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये। नमो नमः सस्पिञ्जराय विषीमते पत्थीनां पतये। नमो नमो बब्लुषाय विव्याधिने नान्नां पतये। नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये। नमो नमो भवस्य हेत्यै जगतां पतये। नमो नमो रुद्राय तताविने क्षेत्राणां पतये। नमो नमः सूताय हन्त्याय वनानां पतये। नमो नमो रोहिताय स्थपतये वृक्षाणां पतये। नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये। नमो नमो भुवन्तये वारिवत्स्कृताय औषधीनां पतये। नमो नमः उच्चैर्घोषाय क्रन्दाय ते पत्तीनां पतये। नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः।
नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्कृकाविभ्यो जिघागं सद्भ्यो मुष्णतां पतये नमो नमः सिग्मद्भ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्मानेभ्यः प्रतिदनानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रगंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यश्च धन्वकृद्भ्यश्च वो नमो नमो मृगयुद्भ्यश्च निभ्यश्च वो नमो नमः श्वभ्यश्च पतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीप्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापकल्बाय च नमो जघन्याय च बुध्नियाय च नमो सौभ्याय च प्रतिसूर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्षाय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावबिन्धते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः
स्वायुधाय च सुधन्वने च नमस्पृत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कप्याय च चावट्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय चातप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमो श्राव्याय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्तीर्त्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतर्याय च चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शप्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किगञ्चिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोप्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्णाय च पर्णश्रद्धाय च नमोपगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनीर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चन ममत याते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तयानो मृडजीवसे इमागं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरमाहते मतिं यथा नः शमनः सद्विपदे चतुष्पदे विश्वं पुष्टन् ग्रामे अस्मिन्ननातुरं मृडानो रुद्रतो नो मयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्च यश्च योश्च मनुराये चेपिता तदश्चाम तव रुद्रप्रणीतौ मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत्तमान उक्ष्णितं मानोऽवधीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनयो मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्ते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च नः शर्म यच्छद्विबर्हा आह स्तुहे श्रुतन्गर्तसदय्युवानं मृगन्न भीममुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निवपन्तु
सेना आह परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भस्तन्वष्ट्वमीढ्वस्तोकायतनयाय मृडय मीढोष्टमः शिवतमः शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिन्वसान आचर पिनाकं बिभ्रदागहि विकीरिद विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतर्यो न्यमस्मन्वितवन्विपत्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृदी सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या तेषागं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवर्णद्वेन्तरिक्षे भव अधि नीलग्रीवाः शितिकण्ठा आह शर्वा अधः क्षमाचराः नीलग्रीवाः शितिकण्ठा दिवगं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरात् नीलग्रीवा विलोहितः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलभृदायव्युदः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागं सश्च दिशो रुद्र वितस्तिरे तेषागं सहस्रयोजनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये एन्तरिक्षे ये दिवि येषामन्नन्वातो वर्षमिषवस्तेभ्यो दश व्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विषो यश्च नोद्वेष्टितं वोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात् यो रुद्रो अग्न्यो यो अप्सूयवौषधीश यो रुद्रो विश्वा भुवन विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्वतुष्टुसुन्धन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा आमहे सौ मनसाय रुद्रं नमो भेर्देववसुरं द्रुवंस्य अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शयन् ये ते सहस्रमयुतं पाशा